श्री शिवपार्वती स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चिविश्वेन्द्रसुपूजिताभ्यां विभूतिपाटिरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिविन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदयाम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलिस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैर्विशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्कासमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवभूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणभृदाभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विश्वेन्द्रसुपूजिताभ्यां विभूतिपाटिरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिविन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदयाम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलिस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैर्विशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्कासमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवभूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्बच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणप्रभृताभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां। भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्घे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विश्वेन्द्रसुपूजिताभ्यां विभूतिपाटिरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिविन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदयाम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां। नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां। कंकालकल्याणवपुर्धराभ्यां। कैलासशैलीस्थितदेवताभ्यां। नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्यां। अशेषलोकैर्विशेषिताभ्यां। अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां। नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां। रविन्दुवैश्वानरलोचनाभ्यां। राकाशशङ्कासमुखाम्बुजाभ्यां। नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां। जरामृतिभ्यां च विवर्जिताभ्यां। जनार्दनाम्बोद्भवभूजिताभ्यां। नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां। बिल्वच्छदामल्लिकदामवृद्भ्यां। शोभावती शान्तवती स्वराभ्यां। नमो नमः शंकर पार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां। जगत्त्रयीरक्षणप्रभृताभ्यां। समस्तदेवासुरपूजिताभ्यां। नमो नमः शंकर पार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां। भक्त्या पठेद्वादशकं नरो यः। स सर्वसौभाग्यफलानि भुङ्क्ते। शतायुरान्ते शिवलोकमेति। चरितं देवदेवस्य महादेवस्य पावनम्। अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं। शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्देन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत्। स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये। दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते। भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विश्वेन्द्रसुपूजिताभ्यां विभूतिपाटिरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिविन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदयाम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलिस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैर्विशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्कासमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवभूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणभृताभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विश्वेन्द्रसुपूजिताभ्यां विभूतिपाटिरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिविन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदयाम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलिस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैर्विशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्कासमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवभूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणप्रभृताभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विश्वेन्द्रसुपूजिताभ्यां विभूतिपाटिरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिविन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदयाम्बुजाभ्यां। अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलिस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्यां अशेषलोकैर्विशेषिताभ्यां अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्कासमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवभूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्बच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणप्रभृताभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्देन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने। शिवरक्षां यदादिशत। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विश्वेन्द्रसुपूजिताभ्यां विभूतिपाटिरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिविन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदयाम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलीस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैर्विशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्कासमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवभूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्बच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणभृताभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विश्वेन्द्रसुपूजिताभ्यां विभूतिपाटिरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिविन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदयाम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलिस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैर्विशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्कासमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवभूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्बच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणभृताभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिव पार्वतीभ्यां। भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरांशीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरुमहेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विश्वेन्द्रसुपूजिताभ्यां विभूतिपाटिरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिविन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्याम् अतिसुन्दराभ्यां अत्यन्तमासक्तहृदयाम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलिस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्यां अशेषलोकैर्विशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्कासमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवभूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्बच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणप्रभृताभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्देन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत। प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्चि विश्वेन्द्रसुपूजिताभ्यां विभूतिपाटिरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिविन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्चररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदयाम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलिस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां शुभापहाभ्याम् अशेषलोकैर्विशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसंभृताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां रथवाहनाभ्यां रविन्दुवैश्वानरलोचनाभ्यां राकाशशङ्कासमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां जटिलन्धराभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनाम्बोद्भवभूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां विषमेक्षणाभ्यां बिल्बच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवती स्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणभृदाभ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां। स्तोत्रं त्रिसन्ध्यं शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम्। गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः। गङ्गाधरं शिरः पातु हालमर्धेन्दुशेखरः। नयने मदनं ध्वंसि कर्णौ सर्पविभूषणः। घ्राणं पातु पुराराते मुखं पातु जगत्पतिः। जिह्वां वागीश्वरः पातु कन्धरां शीतिकन्धरः। श्रीकण्ठः पातु मे कण्ठं स्कन्दो विश्वधुरन्धरः। भुजो भूभारसंहर्ता करौ पातु पिनाकघृक। हृदयं शङ्करः पातु जठरं गिरिजापतिः। नाभिं मृत्युञ्जयः पातु कटिं व्याघ्रजिनाम्बरः। शक्तिनी पातु दीनार्त शरणागतवत्सलः। उरु महेश्वरः पातु जानुनी जगदीश्वरः। जङ्गे पातु जगत्कर्ता गुल्फो पातु गणाधिपः। चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः। एतां शिवबलोपेतां रक्षां यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात्। ग्रहभूतपिशाचाद्याः त्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामाभिरक्षणात्। अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वंशं जगत्त्रयम्। इमां नारायणः स्वप्ने शिवरक्षां यदादिशत प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यः तथा लिखत।